जायते म्रियते वा कदाचिन् नायम् भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयम् पुराणो न हन्यते हन्यमाने शरीरे न जायते म्रियते वा कदाचिन् नायम् भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयम् पुराणो न हन्यते हन्यमाने शरीरे न जायते म्रियते वा कदाचिन् नायम् भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयम् पुराणो न हन्यते हन्यमाने शरीरे न जायते म्रियते वा कदाचिन् नायम् भूत्वा भविता वा न भूयः न जायते म्रियते वा कदाचिन् नायम् भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयम् पुराणो न हन्यते हन्यमाने शरीरे न जायते म्रियते वा कदाचिन् नायम् भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयम् पुराणो न हन्यते हन्यमाने शरीरे न जायते म्रियते वा कदाचिन् नायम् भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयम् पुराणो न हन्यते हन्यमाने शरीरे न जायते म्रियते वा कदाचिन् नायम् भूत्वा भविता वा न भूयः